ॐ नमोऽस्तु अनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुवाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। ॐ नमो कमलनाभाय नमस्ते जलशायिने नमस्ते केशवानन्द वासुदेव नमोऽस्तुते। वासाना वासुदेवस्य वासितं भुवनत्रियं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते। शुभं भवतु कल्याणम् आरोग्यं सुखसम्पदः सर्वशत्रुविनाशाय दीपज्योतिर्नमोऽस्तुते। शुभं भवतु कल्याणम् आरोग्यं सुखसम्पदः मम बुद्धिप्रकाशं च दीपज्योतिर्नमोऽस्तुते। ॐ विघ्नेश्वराय वरदाय सुरप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय श्रुतियज्ञविभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। हरि ओम आनो भद्रा कर्तवो जन्तु विश्वतो दब्धासो अपरीतास उद्भिदः देवानो यथा सदमिद्वृधे असन्न प्रायो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्जिजूयतां देवानां गुंरातिरविनो निवर्तताम् देवानां गुं सख्यमुपसेदिमा वयं देवान् आयुः प्रतिरन्तु जीवसे तान् पूर्वया निविदाहुमहे वयं भगं मित्रमदितिं दक्षमस्त्रिधम् अर्यमणं वरुणगुं सोममश्विना सरस्वती नः सुभगामयस्करत् तन्नो वातो मयो भुवातु भेखजन्तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतन् धिष्ण्याजुवम् तमीशानं जगतस्थस्थुकस्पति धियं जिन्नमवसे भूमहे भयं ऊखानो यथा वेदसामसदवृद्धे रक्षिता पायुरदब्धः स्वस्तये स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वा मरुतः प्रश्निमातरः शुभं जावानो विदधे कुजग्मयः अग्निजिह्वा मनवः शूरचक्षसो विश्वेनो देवा अवसा गमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्रा स्थिरैरङ्गै तुष्टुवागुंसस्तनूभिर्व्यशेषमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा यत्र नः पुत्रासो यत्र पितरो भवन्ति मानो मध्यातिरिखतायुर्गन्तोः अदितिर्द्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्। द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। यतो यतः समीहसे ततो नो अभयं कुरु। शं नः कुरु प्रजाभ्यो भयं नः पशुभ्यः। ॐ गणानन्त्वा गणपतिगुं हवामहे प्रियाणन्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे। वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्म। अम्बे अम्बिके बालिके नमानयति कश्चन सशस्त्रशोकः सुभद्रिकां काम्पीलवासिनीं। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। मातृपितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्रह्मणेभ्यो नमः। ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। श्रीगणेशाय नमः। श्रीमङ्गलमूर्तये नमः। ॐ समुखस्य गदन्तस्य कपिलो गजकर्णगः लम्बोदरस्य विकटो विघ्ननाशो गणाधिपः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः। द्वादशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च परवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभिषिप्तार्थसिद्ध्यर्थ पूजितो यस्सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। ॐ सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतनं हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं चान्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीब्रिजयोर्भूतिर्धुर्वा नीतिर्मतिर्मम। अनन्यश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिं। सर्वेष्वारम्भकार्येषु त्रस्त्रीभुवनेश्वरः देवादिसन्तनसिद्धि ब्रह्मो सानजनार्दनः। विश्रीशं माधवं ढुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुह्यं गङ्गां भवानी मणिकर्णिकाम्। वक्रतुण्ड महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानं ब्रह्मा विष्णुमहेश्वरां सरस्वतीं पूर्णमादौ सर्वकार्यार्थसिद्धये।